बध्नीमोभयमञ्जलिं प्रतिदिनं बन्धच्चिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेलीभुवे कामाक्ष्या घनसारपुञ्जरजसे कामद्रुहश्चक्षुषाम् मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे सद्रीचे नवमल्लिकासु मनसां नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमहसां नैसर्गिकाय द्विषे स्वर्धुन्यासः युध्वनेः मरुचेरर्धासनाध्यासिने कामाक्ष्या स्मितमञ्जरी धवलिमाद्वैताय तस्मै नमः। कर्पूरत्युतिचातुरीम् अतितराम् अल्पीयसीम् कुर्वती दौर्भाग्योदयमेव संविदधति दौशाकरीणाम् त्विषाम् क्षुल्लानेव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मितां शुलहरी कामप्रसूरस्तु मे या पीनस्तनमण्डलोपरि लसत्कर्पूरलेपायते या नीले क्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्या शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेतिमा येषां सन्ततमारुरुक्षति तुलाकक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्बुरप्यसुलभाम् अन्ते वसत्प्रक्रियाम् कामाक्ष्या ममतां हरन्तु मम ते हासद्विषाम् अङ्कुराः आशासीमसु सन्ततं विदधति नैशाकरीं या क्रियां काशानाम् अभिमानभङ्गकलना कौशल्यमा बिभ्रति ईशानेन विलोकिता सकुतुकं कामाक्षि ते कल्मषक्लेशापायकरी चकास्ति लहरी मन्दस्मितज्योतिषाम् आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनम् कन्दर्पस्य विभोर्जगत्त्रयजय प्राकट्यमुद्रानिधेः यस्याश्चामरचातुरीं कलयते रश्मिच्चटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते शम्भोर्या परिरम्भ सम्भ्रमविधौ नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिणी कृतमृदुस्यन्दां कलिन्दात्मजां कल्माषीकुरुते कलङ्कसुषमां कण्ठस्थली चुम्बिनीं कामाक्ष्या स्मितकन्दली भवतु नः कल्याणसन्दोहिनी जेतुं हारलतामिव स्तनतटीं सञ्जग्मुषी सन्ततम् गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपास्रोतसी लब्धुं विस्मयनीयतामिव हरं रागाकुलं कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयं मथ्नातु कामाक्षि मे श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती शीतापि स्मरपावकं पशुपतेः सन्धुक्षयन्ती सदा स्वाभाव्यादधराश्रितापि नमताम् उच्चैर्दिशन्ती गतिम् कामाक्षि स्फुटमन्तरा स्फुरतु नः स्वन्मन्दहासप्रभा
अत्र श्रीसरसीजले तरलितभ्रूवल्लिकल्लोलिते कालिं नादधति कटाक्षजनुषा माधुव्रतीं व्यापृतिम् निर्निद्रामलपुण्डरीककुहना पाण्डित्यमाबिभ्रति कामाक्ष्या स्मितचातुरी मम मनः कातर्यमुन्मूलयेत् नित्यं बाधितबन्धुजीवमधरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरस्कर्तारमप्याश्रिता या वै मल्यवती सदैव नमतां चेतः पुनीतेतराम् कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दहासप्रभा द्रुह्यन्ती तमसे मुहुः कुमुदिनी साहाय्यमाभिप्रति यान्ति चन्द्रकिशोरशेखरवपुः सौधाङ्गणे प्रेङ्गणम् ज्ञानाम्भोनिधिवीचिकां सुमनसां कूलङ्कषां कुर्वती कामाक्ष्याः स्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरत्र वदातु कर्दमरुचा कल्माषतां बिभ्रति हंसौघैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः वक्षोजन्मतुषारशैलकटके सञ्चारमातन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते कम्बोर्वंशपरम्परा इव कृपासन्तानवल्ली भुवः संफुल्लस्तबका इव प्रसृमरा मूर्ता प्रसादा इव वाक्पीयूषकणा इव त्रिपथगा पर्यायभेदा इव भ्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके वक्षोजे घनसारपत्ररचना भङ्गी सपत्नायिता कण्ठे मौक्तिकहारयष्टिकिरण व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्ब पल्लवपुटे प्रेङ्खत्प्रसूनायिता कामाक्षि स्फुरता मदीय हृदये त्वन्मन्दहासप्रभा येषां बिन्दुरिवोपरि प्रचलितो नासाग्रमुक्तामणिः येषां दीनैवाधिकण्ठमयते हारकरालम्बनम् येषां बन्धुरिवोष्ठयोररुणिमा धत्ते स्वयं रञ्जनम् कामाक्ष्या प्रभवन्तु ते मम शिवोल्लासाय हासाङ्कुराः व्याजाड्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवैः नित्यं या नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवम् बिम्बं चान्द्रमसं च वञ्चयति या गर्वेण सा तादृशी कामाक्षि स्मितमञ्जरी तव कथं ज्योत्स्नीत्यसौ कीर्त्यते आरूढारभसात् पुरः पुररिपोः आश्लेषणोपक्रमे याते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् ओष्ठौ वेपयति भ्रुवौ कुटिलयत्यानं रयत्
नित्याननम् तां वन्दे मृदुहासपूरसुषमा एकाम्रनाथप्रिये वक्त्रेन्दोस्तव चन्द्रिका स्मितततिः वल्गुस्फुरन्ति सताम् स्याच्चेद्युक्तमिदं चकोरमनसाम् कामाक्षि कौतूहलम् एतच्चित्रमहर्निशम् यदधिकामेषा रुचिं गाहते बिम्बोष्ठद्युमणिप्रभास्वपि च यत्पिब्बोकमालम्बते सादृश्यं कलशाम्बुधेर्वहति यत् कामाक्षि मन्दस्मितम् शोभामोष्टरुचाम्बविद्रुमभवाम् एतद्विदां ब्रूमहे एकस्मादुदितं पुरा किल पपौ शर्वः पुराणः पुमान् एतन्मध्यसमुद्भवं रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिकापत्रश्रीजुषि चञ्चला स्मितरुचः कामाक्षि ते कोमलाः सन्ध्यादीधितिरञ्जिता इव मुहुः सान्द्राधरज्योतिषा व्यालोलामलशारदाभ्रशकलव्यापारमातन्वते क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्रादिदम् मातस्ते सह पाठवीथिमयताम् मन्दस्मितैर्मञ्जुळैः किं चेयन्तु भिदासि दोहनवशाद् एकं तु सञ्जायते कामाक्षि स्वयमर्थितं प्रणमताम् अन्यत्तु दोदुह्यते कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियम् श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृन्मम तापशान्तिविधये किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरी माध्वीजरी शीतला मन्दारस्तबकायते जननि ते मन्दस्मितां शुच्चटा यस्या वर्धयितुं मुहुर्विकसनम् कामाक्षि कामद्रुहो वल्गुर्वीक्षणविभ्रमव्यतिकरो वासन्तमासायते बिम्बोष्ठद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्चटा कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वाशु मे फुल्लन्मल्लिपिनद्दहल्लकमयी मालेवयाप्येषला श्रीकाञ्चीश्वरि मारमर्दितुः पुरो मध्ये मुहुर्लम्बते विभ्राणा शरदभ्रविभ्रमदशां विद्युतमानाप्यसौ कामाक्षि स्मितमञ्जरी किरति ते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगतीश्चालोक्य चैनामहो कामं खेलति नीलकण्ठहृदयं कौतूहलान्दोलितम् प्रेन्दत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्च गुच्छायितम्
वक्त्रेन्दुच्छविसिन्धुवीचिनिचये तेन प्रतानायितम् नैरन्तर्यविजृम्भितस्तनतटे नैचोलपट्टायितम् कालुष्यं कबलीकरोतु मम ते कामाक्षि मन्दस्मितम् पीयूषं तव मन्थरस्मितमिति व्यर्थैव सापप्रथा कामाक्षि ध्रुवमीदृशं यदि भवेः एतत् कथं वा शिवे मन्दारस्य कथालवं न सहते मथ्नाति मन्दाकिनीम् इन्दुं निन्दति कीर्तितेऽपि कलशीपाथोऽधिमीर्ष्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटीमध्ये च सम्मान्यताम् आहा किं जातमनेन हाससुषमाम् आलोक्य कामाक्षि ते कालङ्गीमवलम्बते खलु दशाम् कल्माषहीनोऽप्यसौ चेतः शीतलयन्तु नः पशुपतेरानन्दजीवातवो नम्राणां नयनाध्वसीमसुशरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकरखलीकारे तुषारोत्कराः कामाक्षि स्मर कीर्तिबीजनिकरा त्वन्मन्दहासाङ्कुराः कर्मौघाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरुचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुहद्वेषोद्धोषणचातुरीमिव तिरस्कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये कूलं कृशं मङ्गलम् कुन्दस्पर्धनचुञ्जवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्तीश्वरम् कर्पूरप्रकरा इव प्रसमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहराचोरेण मारागमव्याख्या शिक्षणदीक्षितेन विदुषामक्षीणलक्ष्मीपुषा कामाक्षि स्मितकन्दलेन कलुषस्फोटक्रियाचुञ्चुना कारुण्यामृतवीचिका विहरण प्राचुर्यधुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितो नैषाकरः शीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिम्बो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतप्तम् मिलत्पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यथाम् आनन्दोदयसौधशृङ्गपदवीमारोढुमाकाङ्क्षति नम्राणां नगराजशेखरसुते नाकालयानां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यधाराकिरन् आगच्छन्तमनुग्रहं प्रकटयन्नानन्दबीजानि ते
नासीरे मृदुहासयेव तनुते नाथे सुधाशीतलः कामाक्षि प्रथमानविभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहासयेव गिरिजे मुष्णातु मे किल्बिषम् यं द्रष्टुं विहिते करग्रह उमे शम्भुस्त्रपामीलितम् स्वैरं कारयति स्म ताण्डवविनोदानन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशक्यमेव मनसा मूढस्य मे मौक्तिकम् मार्गं दर्शयतु प्रदीपैव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैशाकरं मण्डलम् हंसैरेव शरद्विलाससमये व्याकोचमम्बोरुहम् स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षि बिम्बं दिवः पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णाति शोभाभरम् मानग्रन्थिविधुन्तु देन रभसादास्वाद्यमाने नव प्रेमाडम्बरपूर्णिमाहिमकरे कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिकां पुनरिमामुन्मीलनं जग्मुषीम् चेतशीलयते चकोरचरितं चन्द्रार्धचूडामणेः कामाक्षि स्मितमञ्जरीं तव भजे यस्यास्त्रिषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्गेशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसृमरानुद्धामया शुण्डया सूनुस्तेऽपि सशङ्गया शुकुहना दन्तावलग्रामणीः गाढाश्लेषविमर्दसम्भ्रमवशाद् उद्दाममुक्ता गुणप्रालम्बे कुचकुम्भयोर्विगलिते दक्षत्विषो वक्षसि या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा मे खेलतु कामकोटिहृदये सान्द्रस्मितां शुच्चटा मन्दारे तव मन्थरस्मितरुचां मात्सर्यमालोक्यते कामाक्षि स्मरशासने च नियतो रागोदयो लक्ष्यते चान्द्रीषु द्युतिमञ्जरीषु च महान् द्वेषाङ्कुरो दृश्यते शुद्धानां कथमीदृशी गिरिसुते शुद्धा दशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिगडैः मन्दाकिनी नह्यते शीतांशुः परिभूयते च तमसा तस्मादनेतादृशे कामाक्षि स्मितमञ्जरी तव वचो वैदग्ध्यमुल्लङ्घते आशङ्के तव मन्दहासलहरीम् अन्यां दृशीं चन्द्रिकाम् एकाम्रेष कुटुम्बिनी प्रतिपदम् यस्याः प्रभासङ्गमे वक्षोजाम्बुरुहेण ते रचयतः काचित्तृशां कौर्मलीम् आस्याम्भो
किञ्च शनकैरालम्बते फुल्लता आस्तीर्णाधरकान्तिपल्लवजये पातं मुहुर्जग्मुषी मारद्रोहिणी कन्दलत्स्मरशरज्वालावलीर्व्यञ्जति निन्दन्ति घनसारहारवलयज्योत्स्नामृणालानि ते कामाक्षि स्मितचातुरी विरहिणी रीतिं जगाहेतराम् सूर्यालोकविधौ विकासमधिकं यान्ति हरन्ति तमः सन्दोहं नमतां निजस्मरणतो दोषाकरद्वेषिणी निर्यान्ति वदनारविन्दकुहरान् निर्धूतजाड्यानृणाम् श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्ठीकुर्युरमी कुबोधघटनाम् अस्मन्मनोमाथिनीं श्रीकामाक्षि शिवङ्करास्तव शिवे श्रीमन्दहासाङ्कुराः एतन्वन्ति निरन्तरं तरुणिमस्तं वीरमग्रामणी कुम्भद्वन्द्वविडम्बिनी स्तनतटे मुग्धाकुताडम्बरम् प्रेगन्धशरदम्बुदायिव शनैः प्रेमानिलैः प्रेरिताः मज्जन्तो मदनारिकण्ठसुषमा सिन्धौ मुहुर्मन्थरम् श्रीकामाक्षि तव स्मितांशुनिकराः श्यामायमानश्रियो नीलाम्भोदरनैपुणीं ततयितो निर्निद्रयन्त्यञ्जसा व्यापारं चतुराननैकविहृतौ व्याकुर्वती कुर्वती रुद्राक्षग्रहणं महेशि सततं वागूर्मिकल्लोलिता उत्फुल्लं धवलारविन्दमधरीकृत्य स्फुरन्ती सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा कर्पूरद्युतितस्करेण महसा कल्माषयत्याननम् श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोऽपि ते आलिङ्गत्यति पीवरां स्तनतटीं बिम्बाधरं चुम्बति प्रौढं रागभरं व्यनक्ति मनसो धैर्यं धुनीतेतराम् वैशद्येन च विश्वतापहरणक्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने कामाक्षि स्मितकन्दलैस्तव तुलामारोढुमुद्योगिनी ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्नादशाम् लावण्याम्बुजिनी मृणालवलयैः शृङ्गारगन्धद्विपग्रामण्यः श्रुतिचामरैस्तरुणिमस्वाराज्यतेजोऽङ्कुरैः आनन्दामृतसिन्धुवीचिपृषतैः आस्याब्जहंसैस्तव श्रीकामाक्षि मथानमन्दहसितैः मत्कं मनः कल्मषम् उत्तुङ्गस्तनमण्डली परिचलन् माणिक्यहारच्छटाचञ्चोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती या वै दध्यमुपैति शङ्करजटा कान्तारवाटी पतत् स्वर्वापि पयसस्मितद्युतिरसौ
कामाक्षि ते मञ्जुला सन्नामैकजुषा जनेन सुलभम् संसूचयन्ती शनैः उत्तुङ्गस्य चिरादनुग्रहतरोरुत्पत्स्यमानं फलम् प्राथम्येन विकस्वरा कुसुमवत् प्रागल्भ्यमभ्येयुषी कामाक्षि स्मितचातुरी तव मम क्षेमङ्करी कल्पताम् धानुष्काग्रसरस्य लोलकुटिलभ्रूलेखया बिभ्रतो लीलालोकशिलीमुखं नववयः साम्राज्यलक्ष्मीपुषः जेतुं मन्मथमर्दिनं जननि ते कामाक्षि हासा स्वयं पल्गुर्विभ्रमभूभृतो वितनुते सेनापतिप्रक्रियाम् यन्नाकम्पतकालकूटकबलीकारे चुचुम्बेन यद् ग्लान्या चक्षुषिरूषितानलशिखे रुद्रस्य तत्तादृशम् चेतो यत्प्रसभं स्मरज्वरशिखिज्वालेन लेलिह्यते तत्कामाक्षि तव स्मितांशुकलिका हेलाभवं प्राभवम् सम्भिन्नेव सुपर्वलोकतटिनी वीचीचयैर्यामुनैः सम्मिश्रेव शशाङ्कदीप्तिलहरी नीलैर्महानीरदैः कामाक्षि स्फुरिता तव स्मितरुचिः कालाञ्जनस्पर्धिना कालिम्नाकचरोचिषां व्यतिकरे काञ्चिद्दशामश्नुते जानीमो जगदीश्वर प्रणयिनि त्वन्मन्दहासप्रभाम् श्रीकामाक्षि सरोजिनीमभिनवाम् येषा यतः सर्वदा हास्येन्दोरवलोकने पशुपतेरभ्येति संफुल्लताम् तन्द्रालुस्तदभावयेव तनुते तद्वैपरीत्यक्रमम् यान्ति लोहितिमानमभ्रतटिनी धातुच्चटाकर्दमैः भान्ति भालगभस्तिमालिकिरणैः मेघावली शारदी बिम्बोष्ठद्युतिपुञ्जचुम्बनकला शोणायमानेन ते कामाक्षि स्मितरोचिषा समदशाम् आरोढुमाकाङ्क्षते श्रीकामाक्षि मुखेन्दुभूषणमिदम् मन्दस्मितं तावकम् नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिग्मताम् शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदम् श्वेतं किञ्च तथा यथा मलिनतां धत्ते च मुक्तामणिः त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपम् सन्तः सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते अस्माकं न धुनोति तापमधिकं धुनोति नाभ्यन्तरम् ध्वान्तं तत्खलु दुःखिनो वयमिदं केनेति नो विद्महे नम्रस्य प्रणय प्ररूढकलहच्छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षि रागेण ते बन्धूकप्रसवश्रियं जितवतो बंहीयसीं तादृशीं
बिम्बोष्ठस्य रुचिं निरस्य हसितज्योत्स्ना वयस्यायते मुक्तानां परिमोचनं विदधत् तत्प्रीतिनिष्पादिनी भूयो दूरतयेव धूतमरुतः तत्पालनं तन्वती उद्भूतस्य जलान्तरादविरतम् तद्धूरतां जग्मुषी कामाक्षि स्मितमञ्जरी तव कथं कम्बोस्तुलामश्नुते श्रीकामाक्षि तव स्मितद्युतिझरी वैदग्ध्यलीलायितम् पश्यन्तोऽपि निरन्तरं सुविमलं मन्या जगन्मण्डले लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातन्वते मन्दाक्षं विरहय्यमङ्गलतरं मन्दारचन्द्रादयः क्षीराब्धेरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षिवलक्षिमोदयनिधेः किञ्चिद्भिदां ब्रूमहे एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरीम् श्रीकाञ्चीपुररत्नदीपकलिके तान्येव मेनात्मजे चाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे कम्पातीरकुटुम्बचङ्क्रमकलाचुञ्चूनि चञ्चूपुटैः नित्यं यानि तव स्मितेन्दुमहसाम् आस्वादमातन्वते शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रथां धूनयन् नैर्मल्यं परमं गतोऽपि गिरिशं रागाकुलं चारयन् लीलालापपुरःसरोऽपि सततं वाचं यमान् प्रीणयन् कामाक्षि स्मितरोचिषां तव समुल्लासः कथं वर्ण्यते श्रोणीचञ्चलमेखलामुखरितं लीलागतं मन्थरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचणम् यद्वैदध्यमुखेन मन्मथरिपुं सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव स्फीतश्वेतिमसार्वभौम सरणि प्रागल्भ्यमप्येयुषी चन्द्रोऽयं युवराजतां कलयते चेटीधुरं चन्द्रिका शुद्धा सा च सुधाझरी सहचरी साधर्म्यमालम्बते ज्योत्स्ना किं तनुते फलं तनुमतामौष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षि रोचिष्णुना सन्तापो विनिवार्यते नववयः प्राचुर्यमङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्दुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं
प्राप्यैव सम्पद्यते। स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते। कामाक्ष्याः स्मितदीधितेर्विशदिमा नैसर्गिको भासते। प्राकाश्यं परमेश्वरप्रणयिनि त्वन्मन्दहासश्रियः। श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीमक्षयाम्। यद्भीत्येव निलीयते हिमकरो मेघोदरे शुक्तिका गर्भे। मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा। हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयत्। मारुद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयत्। आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयत्। कामाक्षि स्मितमञ्जसा तव कथं कारं मया कथ्यते। सङ्क्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् द्विजैः सङ्गमम्। वाणी पद्धति दूरगोऽपि सततं तत्साहचर्यं वहन्। अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिम्। श्रीकामाक्षि तव स्मितामृतरसस्यन्दो मयि स्पन्दताम्। श्रीकामाक्षि महेश्वरे निरुपमप्रेमाङ्कुरप्रक्रमम्। नित्यं यः प्रकटीकरोति सहजामुन्निद्रयन् माधुरीम्। तत्ताधृत्तव मन्दहासमहिमा मातः कथं मानिताम्। तन्मूर्ध्नासुरनिम्नगां च कलिकां निन्दोश्च तां निन्दति। ये माधुर्यविहारमण्टपभुवो ये शैत्यमुद्राकराः। ये वैशद्यदशाविशेषसुभगास्ते मन्दहासाङ्कुराः। कामाक्ष्याः सहजं गुणत्रयमिदं पर्यायतः कुर्वताम्। वाणी गुम्फनडम्बरे च हृदये कीर्तिप्ररोहे च मे। कामाक्ष्या मृदुलस्मितांशुनिकरा दक्षान्तके वीक्षणे। मन्दाक्षग्रहिला हिमद्युतिमयूख आक्षेपदीक्षाङ्कुराः। दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुड द्राक्षाभवं वाक्षु मे। सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः। जात्या शीतलशीतलानि मधुराण्येतानि पूतानि ते। गाङ्गानीव पयांसि देवि पटलान्यल्पस्मितज्योतिषाम्। येनः पङ्कपरम्परामलिनिताम् एकाम्रनाथप्रिये। प्रज्ञानात्सुतरां मदीयधिषणां प्रक्षालयन्तु क्षणात्। अश्रान्तं परतन्त्रितः पशुपतिस्त्वन्मन्दहासाङ्कुरैः। श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः। वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः। श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदम्। प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकम्। मन्दं कन्दलति प्रियस्य वदनालोके समाभाषणे। श्लक्ष्णे कुड्मलति प्ररूढपुलके चाश्लेषणे फुल्लति।
किं त्रैस्रोतसमम्बिके परिणतम् स्रोतश्चतुर्थं नवम् पीयूषस्य समस्ततापहरणम् किं वा द्वितीयं वपुः किं स्वित्वन्निकटं गतं मधुरिमाभ्यासाय गव्यं पयः श्रीकाञ्चीपुरनायक प्रियतमे मन्दस्मितं तावकम् भूषावक्त्र सरोरुहस्य सहजा वाचां सखी शाश्वती नीवे विभ्रमसन्ततेः पशुपतेः सौधीदृशां पारणा जीवातुर्मदनश्रियः शशिरुचेरुच्चाटनी देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी सूतिः श्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः पूर्तिः सूक्तिझरीरसस्य लहरी कारुण्यपातो निधेः वाटिकाचन कौसुमी मधुरिमस्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी जन्तूनां जनि दुःख मृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रह पूर्ण शीतलरुचो नित्योदयं बिभ्रतः श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठाद् आलोकेन निहन्युरन्धतमसस्तोमस्य मे सन्ततिम् उत्तुङ्गस्तनमण्डलस्य विलसल्लावण्यलीलानटीरङ्गस्य स्फुटमूर्ध्वसीमनिमुहुः प्राकाश्यमभ्येयुषी श्रीकामाक्षि तव स्मितद्युतिततिर्बिम्बोष्टकान्त्यङ्कुरैः चित्रां विद्रुममुद्रितां वितनुते मौक्तीं वितानश्रियम् स्वाभाव्यात्तव वक्त्रमेव ललितं सन्तोषसम्पादनम् शम्भोः किं पुनरञ्जितस्मितरुचः पाण्डित्यपात्रीकृतम् अम्भोजं स्वत एव सर्वजगतां चक्षुः प्रियं भावुकम् कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते कुम्भिर्निर्मलमानसैर्विदधते मैत्रीं दृढं निर्मलाम् लब्ध्वा कर्मलयं च निर्मलतरां कीर्तिं लभन्तेतराम् सूक्तिं पक्ष्मलयन्ति निर्मलतमां यत्तावकाः सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन् इन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्थिमुच्चाटयन् हिंसन् संसृतिडम्बरं तव शिवे हासास्वयो मान्त्रिकः श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टताम् क्षेपीयः क्षपयन्तु कल्मषभयान् यस्माकम् अल्पस्मितज्योतिर्मण्डलचङ्क्रमाः तव शिवे कामाक्षि रोचिष्णवः पीडा कर्मठ कर्म घर्म समय व्यापारतापानल श्रीपातानवहर्ष वर्षण सुधा स्रोतस्विनी श्रीकराः श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्ता
कैरवसाहचर्यपदवीरीतिं विधत्ते परम् मन्दारादिषु मन्मथारिमहिषी प्राकाश्यरीतिं निजाम् कादाचित्कतया विशङ्क्य बहुशो वैशद्यमुद्रा गुणः श्रीकामाक्षि तदीयसङ्गमकला मन्दीभवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासनावासनाम् इन्धाने भववीतिहोत्र निवहे कर्मौघचण्डानिलप्रौढिम्ना बहुलीकृते निपतितम् सन्तापचिन्ताकुलम् मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः भाषाया रसनाग्रखेलनजुषः शृङ्गारमुद्रा सखी लीलाजातरतेः सुखेन नियमस्नानाय मेनात्मजे श्रीकामाक्षि सुधामयीव शिशिरा स्रोतस्विनीतावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मितामरधुनी कल्लोलजालेषु ते नैरन्तर्यमुपेत्य मन्मथमरुल्लोलेषु येषु स्फुटम् प्रेमेन्दुः प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः चेतः क्षीरपयोधिमन्तरचलद् रागाख्यमन्ताचल क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितः श्रीसुधाम् स्वादं स्वादमुदीत कौतुकरसा नेत्रत्रयी शाङ्करी श्रीकामाक्षि निरन्तरं परिणमत्यानन्दवीचिमयी आलोके तव पञ्चसायकरिपोः उद्धाम कौतूहलप्रेङ्गत् मारुतघट्टन प्रचलिताद् आनन्ददुग्धाम्बुधेः काचिद्वीचिरुदञ्चति प्रतिनवा संविप्ररोहात्मिका तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा सूक्तिशीलयते किमत्रितनये मन्दस्मितात्ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेर्नुमन्दस्मितम् इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमिम् श्रीकामाक्षि न पारमार्थ्यसरणिस्फूर्तौ निधत्ते पदम् क्रीडालोलकृपासरोरुहमुखी सौधाङ्गणेभ्यः कविश्रेणी वाक्परिपाटिकामृतझरी सूती गृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसितज्योतिष्कणेभ्यो नमः आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविम् कामाक्ष्या मृदुलस्मितांशुलहरी ज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधबलभीमानन्दवीचिमयी